వాసవాన్ని చూస్తుంది కాదు ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే అగజా ఆనన పద్మావతి ఆద్యస్తమస్తి యోగోస్తి నదైకాంతమనస్సరః నదాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున యుక్తాహార విహారస్య युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियमं चित्तम् आत्मन्येवावशिष्यते निःस्पृहः सर्वकामेभ्यः युक्तप्राणां च परं तप कर्माणि परिभक्तानि स्वभावप्रभवैर्गुणैः क्षमोदमस्तपः शौचं शान्तिराजमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोधृतिर्हास्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिको रक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे कर्मण्यभ्यतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यति च सिद्धिं विन्दति मानवः स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावरहितं कर्म तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्मसिद्धिं परमा सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथा प्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मा परं पदं ते शृण्वन्ति पठन्त्येव गीताशास्त्रमहर्निशं न ते वैमानुषा ज्ञेया देवा एव न संशयः ज्ञानाज्ञानकुलं नित्यम् इन्द्रियैर्जनितं च यत् तत्सर्वं नाशमायाति गीतापाठेन तत्क्षणं धिक्तस्य ज्ञानमाचारं स्वतं चेष्टां तपो यशः गीतापठनं नास्ति नागमस्तत्परो जनः संसारसागरं घोरं तर्तुमिच्छति यो जनः गीतानावं समारुह्य पारं याति सुखेन सह गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव वृथा एतान्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभं गतिमाप्नुयात् सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतां ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः। गीतासारं
परसुकधा गीता सा